नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे चतुर्विंशः पाठः। एप्रिल् मासस्य 11 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वम् अष्टकस्यास्य क्रिययैवावधार्यताम् इति कारिकाद्वयम् अधीयमानमस्ति। अत्र वैयाकरणैः प्रतिपाद्यते यत् एतेषां सर्वेषामपि अन्वयः क्रियया एव भवति इति। संबोधनान्तपदानां कृत्वोर्थप्रत्ययानां कारकाणां प्रथमस्य वतिप्रत्ययस्य धातुसम्बन्धाधिकारनिष्पन्नस्य असमस्तः यः नञ् तस्य यस्य च भावेन इति तथा षष्ठी चानादरे इति विहितस्य भावलक्षणविहितयोः भावलक्षण षष्ठी सप्तम्योः अन्वयः क्रियया एव भवति। तत्र सूत्रप्रामाण्यं प्रदर्शयति सर्वेषामपि। यतोहि अग्रे उच्यते एतेषु केषाञ्चित् अन्वयं क्रियां विना अन्यैः सह अन्ये दार्शनिकाः अङ्गीकुर्वन्ति। यथा नैयायिकाः ते नन्यः अन्वयम् अन्यत्र अङ्गीकुर्वन्ति। एवं कारकाणामपि कदाचित् परस्पर अन्वयम् अङ्गीकुर्वन्ति। तदर्थं पूर्वमेव प्रतिज्ञा क्रियते एतेषां सर्वेषामपि अन्वयः क्रियया एव भवति इति। तत्र प्रथमा कारिका अस्माभिः दृष्टा। सम्बोधनान्तं यथा देवदत्त इति सम्बोधनान्तं पदं तस्य क्रियान्वयः भवति तदैव निघातस्य सम्भवः। आमन्त्रितस्य च इति सूत्रेण आमन्त्रितस्य नाम सम्बोधनान्तस्य पदस्य अनुदात्तस्वरः विधीयते। समानवाक्ये निघात युष्मदस्मदादेशाः इति नियमेन यत्र समानवाक्यत्वमस्ति तत्रैव निघातस्य सम्भवः। यदि आमन्त्रितस्य क्रियया सह अन्वयः नाङ्गीक्रियते तर्हि समानवाक्यत्वं न सम्भवति। समानवाक्यत्वाभावे निघातस्य सम्भवः नास्ति, सूत्रमेव व्यर्थम्। अतः सम्बोधनान्तपदानां क्रियान्वयः अङ्गीकर्तव्यः। अनेकतिङन्तस्थले अपि एकवाक्यता भवति इत्यपि तत्रैव प्रतिपादितं। सूत्रकाररीत्या भाष्यकाररीत्या वार्तिककाररीत्या अपि तिङन्ताः अनेके भवितुमर्हन्ति, किन्तु तत्र एकस्यैव तिङन्तस्य प्राधान्यं भवति। एकस्मिन् वाक्ये एकस्यैव तिङन्तस्य प्राधान्यं यद्यप्यन्ये तिङन्ता भवेयुः ते सर्वे गौणाः अथवा प्रधानक्रियां प्रति विशेषणीभूताः। यथा पश्यमृगो धावति इत्यत्र धावनक्रिया दर्शनक्रियां प्रति कर्मत्वेन अन्वेति। एवं पचति भवति इत्यत्र पचति क्रिया भवति क्रियां प्रति कर्तृत्वेन अन्वेति इत्येवं साधनत्वेन अन्वयः भवितुमर्हति। एकस्याः एव क्रियायाः प्राधान्यं भवति। कृत्वोर्थाः त्रयः प्रत्ययाः सन्ति। कृत्वसुच् सुच् धा इति। संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इत्यनेन कृत्वस् इति प्रत्ययः विधीयते। पञ्चकृत्वः दशकृत्वः इत्यादिषु। द्वित्रिभ्यां द्वित्रिचतुर्भ्यः सुच् च इत्यनेन द्वित्रिचतुर् इति त्रयाणाम् अथवा तिसृणां संख्यानां सुच् प्रत्ययः विधीयते। बहोर्धा बहु इत्यस्य अविप्रकृष्टकाले धा इति प्रत्ययः विकल्पेन विधीयते। इत्येवं त्रयः प्रत्ययाः कृत्वोर्थाः इति उच्यन्ते। तत्र सूत्रेणैव क्रियायाः अभ्यावृत्तिगणने, अभ्यावृत्तिः नाम पुनः पुनः प्रवृत्तिः, तस्य गणने तस्याः अभ्यावृत्तेः गणने एते प्रत्ययाः विहिताः इत्यतः क्रियान्वयः एव भवितुमर्हति एतेषाम्। कारकं कारके इत्येव अधिकारः
तत्र करोति इति कारकम् इति निष्पत्त्या क्रियार्थकः एव कारकशब्दः अतः क्रियायोगे एव अपादानादिसंज्ञाः भवन्ति इत्यतः कारकाणामपि क्रियायामेव अन्वयः वक्तव्यः प्रथमो वतिः वतिप्रत्ययः द्वाभ्यां सूत्राभ्यां विधीयते तेन तुल्यं क्रिया चेद्वतिः इत्यनेन एकः वतिप्रत्ययः तत्र तस्यैव इति सूत्रेण अपरः वतिप्रत्ययः तत्र प्रथमः वतिप्रत्ययः क्रियायोगे एव भवति तत्रापि सूत्रेणैव उच्यते तेन तुल्यं क्रिया चेत् वतिः तेन तुल्यम् इत्यर्थे भवति क्रिया चेत् यत् तुल्यं सा क्रिया चेत् वतिप्रत्ययो भवति इति स्पष्टम् उच्यते यथा ब्राह्मणवद् अधीते तत्र कश्चित् अस्ति यथा एषः ब्राह्मणवद् अधीते अस्य अध्ययनक्रिया ब्राह्मणस्य अध्ययनक्रियया तुल्या इति क्रिययोः तौल्यमेव तेन प्रत्ययेन प्रतिपाद्यते धातुसम्बन्धाधिकारनिष्पन्नम् धात्वर्थानां सम्बन्धे धातुसम्बन्धे प्रत्ययाः इत्युच्यते तत्र प्रत्ययाः धात्वर्थेन सम्बन्धे यदा विधीयन्ते तदा स्वीयः यः कालः अर्थात् यस्मिन् काले प्रायेण ते प्रत्ययाः दृश्यन्ते तदतिरिच्य अन्यस्मिन्नपि काले भवन्ति इति अर्थः यथा वसन्ददर्श इत्यत्र वसन् इति शत्रुप्रत्ययः अस्ति शत्रुप्रत्ययः प्रायेण वर्तमानकालार्थकः यतोहि वर्तमाने लट् इति लट्लकारः विधीयते लटश्शत्रुशानचा प्रथमासमानाधिकरणे इति लट्लकारस्य स्थाने शत्रुप्रत्ययः विधीयते अतः वर्तमानार्थकः लट् शत्रुप्रत्ययः किन्तु यदा दर्शनक्रियासम्बन्धेन तत्र विधीयते तदा भूतकाले सः शत्रुप्रत्ययः विधीयते अतः अतीतकालिकवासक्रिया अतीतकालिकदर्शनक्रिया एव तत्र अभिप्रेता वसन्तदर्श इत्यत्र न तु वर्तमानकालिकी वासक्रिया इति एवं सोमयाजी अस्य पुत्रः भविता इत्यत्र सोमयाजी इति प्रत्ययः प्रायेण भूतकालार्थकः किन्तु अधुना भविता इति भविष्यत्कालिकक्रियया सह सम्बन्धेन विहितत्वात् सः अपि भविष्यत्कालमेव द्योतयति इत्येवं धातुसम्बन्धाधिकारनिष्पन्नाः एते प्रत्ययाः धात्वर्थेन सम्बन्धे अर्थात् क्रियायोगे एव समर्थयितुं शक्याः यदि क्रियायोगः नोच्यते तर्हि वसन् इति वर्तमानिकालिकस्य शत्रुप्रत्ययस्य समर्थनं कर्तुं न शक्यते यतोहि वासक्रिया तत्र वर्तमानकालिकी न एवम् असमस्तः नञ् नै द्विविधः भवति इति दृष्टं पर्युदासः प्रसज्यप्रतिषेधः इति प्रतिषेधद्वयम् उच्यते पर्युदासस्य विज्ञेयो यत्रोत्तरपदेन नै यत्र उत्तरपदेन नञः अन्वयः भवति यथा न धर्मः अधर्मः न सत्यम् असत्यम् इत्यादिषु तत्र पर्युदासः इत्युच्यते प्रसज्यप्रतिषेधस्तु क्रियया सह यत्र नञ् यत्र क्रियया सह अन्वयः भवति घटः नास्ति अहं न गच्छामि इत्यादिषु तत्र प्रसज्यप्रतिषेधः इत्युच्यते तादृशस्थले नयर्थस्य अभावस्यैव प्राधान्यं क्रियया सह अन्वयः क्रियायाः अभावः नया द्योत्यते अस्मिन् अर्थे समासोऽपि न भवति इत्यतः एव असमस्तनै इत्युच्यते प्रायेण समासो न भवति कदाचित् तु असूर्यं पश्याः राजदाराः इत्यादिषु क्रियान्वयिनः अपि नञः समासो भवति किन्तु ते असमर्थसमासाः क्वचित्काः प्रायेण क्रियया सह अन्वितस्य नञः समासो न भवति तादृशः नै क्रियया सह एव अन्वेति अग्रे इतोपि द्वयमस्ति षट् पदार्थाः अस्माभिः दृष्टाः सम्बोधनान्तं कृत्वोर्थाः कारकं प्रथमः वतिः धातुसम्बन्धाधिकारनिष्पन्नम् असमस्तनञ् इत्येवं षट् पदार्थाः अस्माभिः दृष्टाः इदानीम् अग्रे भावलक्षणसप्तमीं षष्ठीं च अन्वाख्याति शरगोपन् महोदय प्रश्नः अस्ति वा? I was just wondering whether we can the asamasta nanye itself is paryudasa about samasta padam.
Yes, the samasta, the nai in there, na samasta, samasta is paryudasa. That's what Yes, thank you. I mean that prayoga is samasta bhinnaha ityartha yatra that which is not a samasa, that which is not a part of a samasa. तत्र असमस्त इति पदे यः नै अस्ति न समस्तः समस्तः इति तत्र पर्युदासः सत्यम्। अस्तु अग्रे पश्यामः। यस्य च भावेन भावलक्षणम् इति सूत्रमस्ति। भावलक्षणसप्तमी उच्यते। लौकिकप्रयोगे तु सतिसप्तमी इति प्रसिद्धा एषा। इत्यत्र भावनार्थक भावशब्देन तद्योगे साधुत्व अन्वाख्यानलाभात् भावेन भावलक्षणम् इति उच्यते। तत्र कौमुद्याम् अर्थः लिख्यते यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी स्यात्। भावपदार्थः क्रियावाचकः। सो अत्र भावलक्षणसप्तम्याः किं लक्षणं नाम ज्ञापकं बोधकम् इत्यर्थः। एका क्रिया अपरस्याः क्रियायाः ज्ञापिका भवति, अर्थात् क्रियाकालस्य, न तु क्रियायाः इत्युक्ते कस्मिन् समये गतः इति यदि प्रश्नः तदा क्रियान्तरेण। इदानीं तु किम् उच्यते, इदानीं यदि समयः अस्ति तर्हि 3 4 इत्यादि उच्यते, किन्तु तथा न। पूर्वं तु तथा समयस्य गणना नासीत्। सो अन्यां क्रियां निर्ज्ञातकालिका या क्रिया तस्याः आश्रयेण अनिर्ज्ञातकालिकायाः क्रियायाः बोधनं भवति। यथा गोषु दुह्यमानासु गतः। गोदोहनं कस्मिन् समये भवति इति निश्चितं, प्रसिद्धं, सर्वे जानन्ति, अथवा तस्मिन् प्रसंगे ये बोधनीयाः ते जानन्ति। गोषु दुह्यमानासु गतः। सो यस्मिन् समये गोदोहनं प्रचलति स्म तस्मिन्नेव समये तस्य गमनम् आसीत् इत्येवं गमनक्रिया गोदोहनक्रियया बोध्यते। अतः यस्य भावेन नाम गवां क्रियया, गवां या दोहनक्रिया तया क्रियया क्रियान्तरं नाम गमनक्रिया लक्ष्यते। अतः तद्वाचकस्य गोपदस्य एवं दुह्यमाना इति गवामेव विशेषणं, तस्य च सप्तमी विभक्तिः भवति। यस्य भावेन भावलक्षणं, यस्य क्रियया क्रियान्तरं लक्ष्यते। तत्र तु स्पष्टं भावपदेन क्रियान्वयः उक्त एव। गोकर्मक दोहनकालिक भूतकालिक गमनाश्रयः इति बोधः। गोकर्मकं दोहनं तत् समकालिकं गमनम्, उभयमपि भूतकालिकं। गोषु दुह्यमानासु गतः, सो गतः इति भूतकालिकक्रिया, अतः गोकर्मक दोहनकालिक भूतकालिक गमनाश्रयः इत्येवं बोधः भवति। अतः अत्र क्रियायोगः स्पष्ट एव सूत्रेणैव उच्यते। यस्य च भावेन भावलक्षणम् इत्यत्र भावनार्थक भावशब्देन। अत्र भावशब्दस्य कः अर्थः इति चेत् भावना नाम व्यापारः अथवा क्रिया इत्येव अर्थः। अस्माभिः पूर्वमपि भावे इत्यादिषु दृष्टं। भावार्थे यत्र प्रत्ययाः विधीयन्ते तत्र भावो नाम धात्वर्थः इत्युक्त्वा तत्रापि क्रिया एव अन्ततो गत्वा क्रिया एव अभिप्रेत। एवम् अत्रापि क्रिया एव अभिप्रेत। अतः यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी। एवं षष्ठी चानादरे इति तदग्रिमसूत्रे अपि। यस्य च भावेन भावलक्षणं षष्ठी चानादरे इत्येव सूत्रक्रमः। तत्र किमुच्यते, षष्ठी च भवति। यस्य च भावेन भावलक्षणम् इत्यत्र सप्तमी इति अनुवर्तते। षष्ठी च, अतः षष्ठी सप्तम्यौ भवतः। कदा? अनादराधिक्ये द्योत्ये। अनादराधिक्ये भावलक्षणे षष्ठी सप्तम्यौ स्तः। अत्र यस्य च भावेन भावलक्षणम् इति पूर्णम् अनुवर्तते। इयमपि भावलक्षणविभक्तिः एव। यत्र एकया क्रियया क्रियान्तरं द्योत्यते तत्र च पूर्वकालिकक्रियावन्तं प्रति अनादरः अपि बोध्यते। तत्र षष्ठी सप्तम्यौ भवतः इति सूत्रस्य अर्थः। यथा पुत्रे रुदति अथवा पुत्रस्य रुदतः प्राव्राजीत् इति प्रयोगः। पुत्रे रुदति प्राव्राजीत्, पुत्रस्य रुदतः प्राव्राजीत्। षष्ठ्यामेव स्वारस्यम्. So it is, even though the sutra says Shashti and Saptami, so it is only the Shashti which gives emphasis on the Anadara.
So as the child was crying, he took sannyasa, pravrajit. Pravrajanam nama sannyasa swikaranam ityarthah. Prutatah putrasya pravrajit iti prayogah. Tatra yasmin kale putraha rodanam kritavan, putrasya rodana kriyaya pravrajana kriya lakshyate. तत्र च रोदनक्रियां प्रति अथवा रोदनक्रियावन्तं पुत्रं प्रति अनादरः अपि बोध्यते इत्यर्थः रोदनकालिकम् अतीतकालिकम् अनादरविशिष्टं प्रव्रजनं तत्र प्रव्रजनक्रिया अनादरेण सहिता इत्यर्थः अत्रापि भावेन भावलक्षणम् इति अनुवर्तते इत्यतः क्रियायोगः स्पष्ट एव एवञ्च संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोवतिः धातुसम्बन्धाधिकार निष्पन्नम् असमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयम् यस्य च भावेन भावलक्षणम् इति षष्ठी च इति अर्थात् षष्ठी चानादरे इति उदितं नाम उक्तं द्वयम् भावलक्षण सूत्रद्वयम् साधुत्वं षष्ठी चेत्युदितं द्वयं साधुत्वं क्रिययैवात्र इत्युच्यते साधुत्वम् इति तत्स्वरूपं तु वक्ष्यते साधुत्वं नाम किम् इति प्रश्नः व्हाट इज इट दैट वी कॉल एज साधु तत्र अग्रे सः वक्ष्यति अत्र नास्ति इति चिन्तयामि अस्मिन् प्रकरणे साधुत्वं नाम किम् पुण्यजननयोग्यत्वं साधुत्वं सो व्हाट इज अ साधु शब्द एतदेव परमलघुमञ्जूषायामपि उच्यते पुण्यजनकतावच्छेदकत्वं साधुत्वम् इति पुण्यजननयोग्यत्वं साधुत्वं तत्र जनकतावच्छेदिका च जातिः तज्ज्ञापकं च कोशादि व्याकरणादि च सो साधुत्वं नाम किं यस्य शब्दस्य प्रयोगेन पुण्यं जायते स शब्दः साधुः इत्येव समानायाम् अर्थावगतौ शब्देन चापशब्देन शास्त्रेण धर्मनियमः इत्युच्यते भाष्ये अर्थस्य अवगमनं तु साधुशब्दैरपि भवति असाधुशब्दैरपि भवति दोषयुक्तं प्रयुञ्जते चेदपि वयं प्रकरणादिना अवगन्तुं शक्नुमः so most of the cases unless it is totally garbled we are able to understand even if the words are not correct are not grammatically correct यदा बालाः भाषन्ते यदा वा अज्ञाः भाषन्ते तदा अर्थस्य अवगमनं तु भवत्येव किन्तु किं न भवति इति चेत् शास्त्रेण धर्मनियमः साधुशब्दप्रयोगे धर्मः इति नियमः शास्त्रेण क्रियते अतः अभ्युदयः अथवा पुण्यं येन भवति स शब्दः साधुः पुण्यजननयोग्यत्वं साधुत्वं तत्र जनकतावच्छेदिका च जातिः पुण्यजनकतावच्छेदिका जातिः so the class of sadhu shabdas is that which is found with the attribute of producing or generating punya tad jnapakam cha katham jnayate ke shabdaah sadhavah iti katham jnayate iti chet koshadi vyakaranadi cha so kosha vyakarana are such and such tools help us in knowing which are sadhu shabdas because punya janana is not directly perceivable कोशादीनां व्याकरणादीनां च साहाय्येन साधुत्वम् अभ्युपगम्यते किन्तु वस्तुतः पुण्यजननयोग्यत्वं साधुत्वम् अत एव कदाचित् अपाणिनीयाः अपि शब्दाः शिष्टप्रयोगत्वात् अङ्गीक्रियन्ते so that is why the cardinal rule of व्याकरण प्रयोगशरणाः वैयाकरणाः प्रयोगः नाम कीदृशः पुण्यजननयोग्यः प्रयोगः शिष्टप्रयोगाः साधवः तत्र व्याकरणेन साधुत्वं न उत्पाद्यते it is not vyakarana which makes a word correct so vyakarana just gives an indication of what are the correct words so the correctness of a word is because of punyajanana yogyatva and not because of vyakarana niyamanugunatva it is the distinction is very clear in our shastras whatever the modern or the western thought our shastras have always maintained this that it is not grammar which generates or which certifies that okay these are sadhu shabdas grammar only tries to analyze the prayogas which are existent and if there is a conflict the prayoga wins
if it is a Shishta Prayoga, it will win. Okay, so of course there are always the boundaries are hazy. Ke Shishtaha Tesham Prayogaha Katham Jnayante Kesham Punyajananatvam Ityadi Asti. It's not a easy thing. Kintu theoretically this is how we define sadhutva. Yes. Yes, Swaminathan Mahodaya, Prashna अस्ति वा? Yes. What is a punya jana means? Punyam janayati. Amam, shruyate. Punyam janayati, that which produces punya. Sadhu shabdasya prayogena punyam labhyate iti vishwasaha. So, sadhu shabdanam prayogena punyam is punya. I mean, punya is an undefinable word or an untranslatable word. Yeah, I was wondering, punya is like a meaning sometimes, but Sorry? In the Uttara Ramacharita, one example is the curse, Ashtavakra makes a curse, but makes a statement, it sounds like a curse, however it ends up to be a blessing, just like the beginning sloka of Ramayana, right? So now if you take that example in your discussion, so the punya jana means the way it is interpreted supposed to be correct, or it is, in other words, you are subject to the interpretation of prayoga, which is No, we're not talking about the artha at all. I mean, here we're not talking about the meaning. I mean, we're not going into the meaning at all. So, punya jananam, I mean, simply means that if you are using the correct words, there is some merit that you accumulate due to the just the utterance of correct prayogas. That is eka shabdaha sushtugyataha samyak prayuktaha swarge loke kamadhuk bhavati ityuchyate. So it is just the shabda prayoga. Forget the meaning. I mean, we are not worried about in what it conveys or what is the meaning out of it. In this case, it is only about the words. Shabda pramanakaha. So just the usage of the correct usage of a word produces punya. Punya as opposed to the papa. We know what it is. So abhyudayakari bhavati. The Mahabhashyakara himself says sadhu shabda prayogaha abhyudayakari bhavati. It generates some punya, and that is why we insist on words being sadhu. Thank you. One moment, please. The Paspashanika of the Mahabhashya has a very interesting discussion. I mean, the Mahabhashya always is very interesting, especially in the Paspashanika. There is a wide discussion on why Vyakarana at all and what is Vyakarana doing. So, tatra saha bahu samyak udaharanani dadati. Yatha kaschit ghatam icchan kaschit kumbhakara kulangatva kuru ghatam iti vadati na tatha kopi वैयाकरणस्य समीपं गत्वा मया प्रयोक्तव्याः शब्दान् कुरु इति कोऽपि न पृच्छति प्रयोगं कुर्वन्ति लोकाः इत्येव सो तर्हि किं व्याकरणं किमर्थं किं क्रियते भवान् न हि व्याकरणेन प्रयोगः नियन्त्रयितुं शक्यः व्याकरण कैन नॉट रेग्युलेट प्रयोगस् सो प्रयोगस् हैपन तर्हि किमर्थमस्ति व्याकरणम् इत्यादि बहुधा विचारणं क्रियते तत्र अन्ते सिद्धान्तः अयमेव अभ्युदयकारी भवति साधुशब्दस्य प्रयोगेन अभ्युदयः भवति इत्येव सिद्धान्तः अत एव पुण्यजननयोग्यत्वं साधुत्वं तत्र जनपदावच्छेदिका च जातिः तद् ज्ञापकं च साधुत्व ज्ञापकं न तु साधुत्व जनकं so being included in kosha or being according to the rules of vyakarana does not produce sadhutva in a word is sadhu or it is asadhu so we know which words are sadhu or which words are asadhu through instruments such as kosha or vyakarana so etesham sadhutvam kriyaya eva ayam bhavah भूवादिसूत्रादिषु प्रायशः क्रियाशब्देन भावना व्यपदेशात् तत्र तस्य सांकेतिकी शक्तिः सो क्रिययैव इति सावधारणं सः वदति किमर्थम् इति चेत् क्रिया शब्दस्य अर्थविषये एव बहुधा विवादाः अन्ये दार्शनिकाः when they
when all other arguments are not standing, they make this one argument, kriya. So what is kriya? So kriya ityanena action, vyaparaha uchyate iti tu sarvaprasiddham. Tathapi vadartham kim vadanti, kriyate iti kriya. That which is made or that which is generated is kriya iti nishpatya. Kriya shabdasya phalarthakatvam bhavatu. Phalamathrasya dhatvarthatvam evastu iti purvapakshah. So this keeps repeating again and again. So whenever, even though there are very specific references to kriya, tatrapi kriya shabdasyaiva nishpatya यौगिकम् अर्थं स्वीकृत्य फलवाचकत्वम् अङ्गीकृत्य फलमात्रस्य धात्वर्थत्वं विशिष्य मीमांसकाः अङ्गीकुर्वन्ति. तस्य निरासार्थं सः क्रिययैव इति सावधारणं वदति. तत्र क्रियाशब्देन भावना व्यपदेशात् भूवादिसूत्रादिषु भूवादयो धातवः इत्यादिषु सूत्रेषु प्रायेण सर्वत्र क्रिया इति यत्र यत्र उपयुज्यते भाष्यकारेण तत्र भावना व्यपदेशात् भावना अथवा व्यापारः एव उद्दिश्यते न तु फलं. तत्र तस्य सांकेतिकी शक्तिः नाम रूढिः इत्यर्थः. सो शक्ति, दट् इस् पदपदार्थयोः सम्बन्धः शक्तिः, तत् त्रिविधं भवति. शक्तिः रूढिः, योगः, योगरूढिः इति त्रेधा शक्तिः. रूढिः नाम अवयवार्थ अनुसन्धानं विना समुदायेन यत्र कश्चिदर्थः प्रतीयते सा रूढिः. तत्र प्रकृतिप्रत्यययोः विवेचनं न भवति. यत्र तु प्रकृतिप्रत्ययविवेचनेन अर्थः बुध्यते सः योगः इत्युच्यते. सांकेतिकी शक्तिः नाम रूढिः, संकेतः नाम कन्वेन्शन् इत्यर्थः. सो क्रियाशब्दस्य भावना व्यपदेशात् भावनायामेव सांकेतिकी शक्तिः. सो द वर्ड क्रिया इज रूढ इन द सेन्स ऑफ एक्शन और व्यापार. फलांशे क्वाचित्कः क्रियते इति यौगिकः प्रयोगः. फलम् अपि कदाचित् उच्येत, तत्र तु यौगिकः नाम क्रियते इति कर्मार्थे प्रत्ययं निष्पाद्य. सो दट् विच इज जनरेटेड इत्येवं क्वाचित्कः क्रियते इति यौगिकः प्रयोगः. अनयोः अर्थयोः कः स्वीकरणीयः इति चेत् योगाद् रूढिः बलीयसी इति सामान्यः नियमः सर्वत्र भवति. कदाचित् बहुत्र एवं भवति. यथा मण्डपः इति शब्दः अस्ति, तस्य मण्डप इत्युक्ते गृहविशेषः. So it means a hall or a house is called mandapa. Tatra tasya rudhihi. So by rudhi it indicates a house. Mandam pivati iti mandapaha. So ityarthe. So the liquid on rice. So when you cook rice, so the liquid which stands on the top is called manda. So mandam pivati ityarthe api mandapa shabdaha nishpadayitum shakyah. Tasmin arthe yaugikaha. So by, if you look at manda and pa, if you split the prakriti pratyaya etc., you get the artha, you get a different meaning. Mandapanakarta ityartha budhyate. Kintu yatra yatra mandapaha iti prayujyate prayena asmabhihi rudhyarthaha eva grhyate. Kadachittu prakarana visheshat, because of very specific context. Knowing the context, we will have to mandam pivati ityevam api arthaha bhavitum अर्हति इति यौगिकार्थस्य बोधः भवति. किन्तु रूढस्य अर्थस्य बोधः साक्षात् भवति. So रूढि is always much quicker than yoga, because you don't have to analyze the prakriti pratyaya, understand their separate meanings and then relate them to get at the meaning. Okay. अतः रूढिः यत्र अस्ति सा बलीयसी इति नियमः अस्ति. तथा च संज्ञा शब्दस्य अनपेक्ष्य प्रवृत्तत्वेन बलवत्वात्. This itself is also called samnya or sanketa or rudha. Is all something is called that tena prasiddhihi yatra asti तत्र अनपेक्ष्य प्रवृत्तत्वेन बलवत्वात्. अनपेक्ष्य नाम प्रकृति प्रत्यय शक्तिम् अननुसन्धाय का प्रकृतिः कः प्रत्ययः इत्यादि विचारणां विना प्रवृत्तत्वेन बलवत्वात्. अतएव योगाद् रूढिः बलीयसी इत्युच्यते. सो रूढि इज नथिंग बट संज्ञा और संकेत.
that which is famously known as it, okay, without wondering why it is called so. Say a car is a car. Why? There is nothing there, so it is a rudhi. So तादृशाः रूढशब्दाः तत्तेषां रूढ्यर्थः सुलभतया बुध्यते न तु योगार्थः। तथा च संज्ञाशब्दस्य अनपेक्ष्यप्रवृत्तत्वेन बलवत्वात् भावनान्वये एव साधुता लभ्यते। अतः क्रियाशब्दस्यापि व्यापारे अथवा भावनायामेव सांकेतिकी शक्तिः अथवा रूढिः। फले तु योगः, योगाद् रूढिर्बलीयसी इत्युक्तत्वात् अत्र सर्वत्र भावना एव उद्दिश्यते, भावनान्वये एव साधुता लभ्यते। अत एव संज्ञाशब्दप्राबल्यात् रथन्तरम् उत्तराग्रन्थपठितऋक्ष्वेव गेयम् न तु वेदे तदुत्तरपठ्यमानऋक्षु इति नवमे निर्णीतम्। So this is an answer to मीमांसकास्. मीमांसकैरेव उच्यते क्रिया इत्युक्ते क्रियते इति क्रिया अतः फलम् इत्यर्थः इत्यादि। अतः मीमांसकानामेव काञ्चित् युक्तिं प्रदर्शयति। योगाद्रूढिर्बलीयसी इति तु मीमांसकैरपि अङ्गीक्रियते इत्यत्र एकं प्रमाणं प्रदर्शयति। रथन्तरम् इत्यस्ति साम, okay, so it is a sama verse belonging to the Samaveda. Rathantaram iti nama. Tatra yad yonyam taduttaryor gayati ityuchyate. So the text of the Samaveda is of two kinds. One is called the Yoni Grantha and the other is called the Uttara. So there is something which says yad yonyam tat uttarayoho gayati. Yonyam yat sama pathyate. तत् उत्तरयोः गायति इत्यस्ति। तत्र उत्तरशब्देन किं विवक्षितम् इति प्रश्नः। यतोहि उत्तर इति चेत् उत्तराग्रन्थः, उत्तरा इति कासाञ्चित् ऋचां संज्ञा, सामवेदस्य कश्चित् भागः। The Samaveda has many riks repeating from the Rigveda. Okay, so some of those are designated by the name Uttara. So Uttara is the name. It is a samnya, that is a sanketa of a particular portion of the Samaveda. Uttara also means the one which comes immediately after. Okay, so idanim yadyonyam taduttarayor gayati ityasti. Idanim rathantaram kutra gatavyam. Uttara iti yasam samnya asti तादृश ग्रन्थे गातव्यं वा अथवा वेदे तदुत्तर पठ्यमान ऋक्षु। रथन्तरोत्तरम् इत्युक्ते तदनन्तरं याः ऋचः पठ्यन्ते तत्र गेयं वा इति प्रश्नः। तत्र नवमे नाम तेषां किं नवमः अध्यायः अस्ति मीमांसायाः। द्वादशलक्षणी इत्युच्यते, 12 अध्यायाः मीमांसे। तत्र नवमाध्याये एवं निर्णीयते। किं निर्णीयते? रथन्तरम् उत्तराग्रन्थपठितऋक्ष्वेव गेयम्। उत्तराग्रन्थः नाम यासां संज्ञा अस्ति उत्तरा इति तत्रैव गेयं, न तु वेदे तदुत्तरपठ्यमानऋक्षु। किमर्थं? संज्ञाशब्दप्राबल्यात्। संज्ञाशब्दः प्रबलः. So a samnya will overrule any other meaning for that particular word. Say when we say vriddhi in case of vyakarana, so the samnya which is given will overrule any other meaning for vriddhi automatically. Similarly, atra uttara iti atra samnya asti. Samnya is nothing but rudhi. It is a sanketa. Okay. So tasyaiva prabalyam bhavati. अनपेक्ष्य प्रवृत्तत्वेन किन्निमित्तं प्राबल्यम् इति चेत् अनपेक्ष्य प्रवृत्तिः डस् नाट् रिक्वैर् एनी अनालिसिस् ऑफ प्रकृति प्रत्यय, अतः शीघ्रं बोधः भवति। अत एव तस्य प्राबल्यम् इति नवमे निर्णीतं। मीमांसकैरपि अयं न्यायः उपयुज्यते, योगाद्रूढिः बलीयसी इति। तेनैव नियमेन अत्रापि क्रियाशब्दः भावनावाचकः एव, भावनान्वयः एव भवति एतेषां, न तु क्रियाशब्दस्य फलार्थकत्वम् इति कौण्डभट्टेन प्रतिपाद्यते। अत्र कश्चित् प्रश्नः। So clarity of meaning is more important for a sadhu shabda. No. See, the shabda being sadhu has nothing to do with meaning at all. I mean, shabda, a particular form,
By shabda we mean the particular form of a word. It is either sadhu or asadhu, irrespective of what it means. So he says, say you have a word gauhu, you also have a word gavi. Both of them mean a cow. Okay. And everybody will understand, as in maybe we don't understand because we are not exposed to it, but in that day everybody will understand whether you say gauhu or you say gavi, sarvesham api arthabodhastu bhavati. Tathapi goshabdah nama gauhu ityeva prayoktavyam gavi iti na prayoktavyam ityuchyate. Kimartham iti chet gauhu iti sadhu shabdah tasya prayoge dharmah गावी इत्यसाधु शब्दः अतः तस्य प्रयोगे धर्मः नास्ति इत्येव उत्तरम् तत्र अर्थस्य विवेचनमेव नास्ति it does not matter what is the meaning so the particular form of a word is correct and or sadhu and other forms are asadhu so what is this sadhu how do we define sadhutva what does it mean does it mean that only if it caters to the meanings of rules of vyakarana is sadhu not always. Even those which may not cater to the rules of Vyakarana may be sadhu. So 90% of the cases we can know sadhu shabdas through Vyakarana, but not 100%. Atayeva, so Vyakarana niyamanvayitvam sadhutvam iti nochyate. So we do not define sadhutva as being in accordance to the rules of Vyakarana. Because the rules of Vyakarana are not that which determine whether a word is sadhu or not. So what is it which is the determining factor? It is the punya janakatva. Those words which are which generate punya are sadhus and the others are asadhus. But Vyakarana is a major tool for knowing sadhutva, which shabdas are sadhus. Okay, so that's a different matter. So idanim prashnaha tu kriya shabdasya arthasya vishaye. Kriya nama kim? Kriya nama bhavana va? Kriya nama phalam va? So kim abhipretam kriya shabdena iti prashne मीमांसकैरुच्यते kriya ityukte phalam iti tattu na bhavati kriya shabdah rudhya vyaparam bhavanamev bodhayati yogadrudhir baliyasi iti nyayena phalam ityarthah tu yaugikah atah tarapekshaya rudharthasya प्राबल्यं भवति यथा भवद्भिः रथन्तरस्य विषये अङ्गीक्रियते एवम् अस्माभिरपि क्रियायाः विषये रूढत्वात् भावना इत्यर्थः एव स्वीक्रियते न तु फलम् इत्यर्थः स्पष्टम् एनी क्वेश्चन्स् किंच फलांशोऽपि भावनायां विशेषणं कारकाण्यपि क्वचित् तथा भूतानि इति गुणानाञ्च परार्थत्वात् असम्बन्धः समत्वात् स्यात् इति न्यायेन सर्वे सेवकाः राजानमिव भावनायामेव परस्परनिरपेक्षाण्यन्वियन्ति He also says फलांशः भावनायां विशेषणं भवति यथा विक्लित्यनुकूला भावना इत्यादिषु फलांशः भावनायां विशेषणं भवति कारकाण्यपि तथा भूतानि कारकाण्यपि भावनायां विशेषणी भूतानि इति गुणानाञ्च परार्थत्वात् असम्बन्धः समत्वात् इति जैमिनी सूत्रेष्वेव उक्तं मीमांसा सूत्रमेव उदाहरति गुणानां परार्थत्वात् सर्वे गुणाः परार्थाः नाम द्रव्यार्थाः so all the gunas are attributes of dravya pararthatvat asambandhah samatvat parasparam gunanam anvayah na bhavati samatvat they are all on the same stature whereas the dravya is in a different stature atah gunanam sarvesham gunanam kutra anvayah bhavati dravya eva anvayah bhavati parasparam gunanam anvayah na bhavati गुणानांच परार्थत्वात् असम्बन्धः समत्वात् इति जैमिनी सूत्रे उच्यते एवमेव अत्रापि सर्वे पदार्थाः फलं कारकाणि इति सर्वे अपि भावनार्थकानि अतः भावनायामेव अन्वयः परस्परान्वयः न भवति सर्वे सेवकाः राजानम् इव यथा बहवः सेवकाः सन्ति सर्वेपि सर्वेषां सेवकानां स्वामी राजा अतः सर्वे सेवकाः राजानमेव सेवन्ते न तु परस्परं सेवन्ते
So there is no paraspara sambandha there. So Raja is the ultimate matter. So everybody is finally related to the Raja. So in this case, king or the queen is Bhavana. Ataha Bhavanayameva paraspara nirapekshani anviyanti. So without attaching to each other, they all relate directly to the Bhavana. किंच फलांशोऽपि भावनायां विशेषणं कारकाण्यपि क्वचित् तथा भूतानि इति गुणानां च परार्थत्वाद् असम्बन्धः समत्वात् स्यात् इति न्यायेन सर्वे सेवकाः राजानम् इव भावनायामेव परस्परनिरपेक्षाणि अन्वियन्ति न हि भिक्षुकः. So there is a typing error here. नहि भिक्षुकः भिक्षुकान्तरं याचितुम् अर्हति सत्यन्यस्मिन् अभिक्षुके इति न्यायः. So he quotes several nyayas. So one is the gunanancha pararthatvat. Second is sarve sevakaha rajanamiva. So these are all examples. So bhikshukaha bhikshukantaram na yachitum arhati. A beggar will not beg from another beggar. Both of them are beggars. So both of them will depend on somebody who has money. So beggars do not depend on each other. Sati anyasmin abhikshuke. यदि अभिक्षुकाः एव न सन्ति तदा तु परस्पराश्रयणं भवितुम् अर्हति. किन्तु यत्र अभिक्षुकः धनवान् कश्चित् अस्ति तर्हि सर्वे भिक्षुकाः तं धनिनमेव आश्रयन्ति न तु परस्परं. न हि भिक्षुको भिक्षुकान्तरं याचितुम् अर्हति सत्यन्यस्मिन् अभिक्षुके इति न्यायेनापि फलं त्यक्त्वा भावनायामेव अन्वियन्ति इति मीमांसका अपि मन्वते. So एतदपि मीमांसकैः उच्यते. अर्थात् तैः अपि भावनायाः एव प्राधान्यम् उच्यते किल आख्याते तिङन्ते. अतः तेन फलं त्यक्त्वा भावनायामेव अन्वियन्ति इति मीमांसकाः अपि मन्वते. एवञ्च विशेष्यतया कारकादिप्रकारकबोधं प्रति धातुजन्यभावनोपस्थितिः हेतुः इति कार्यकारणभावस्य क्लिप्तत्वात्. So विशेष्यतया कारकादिप्रकारकबोधं प्रति यत्र कारकादयः प्रकारीभूताः तत्र विशेष्यं किं भवति धातुजन्यभावनोपस्थितिः. धातुना उपस्थिता भावना एव विशेष्यतया प्रतीयते इति कार्यकारणभावस्य क्लिप्तत्वात्. सो अयं कार्यकारणभावः अङ्गीकर्तव्यः. यत्रापि पक्तापाचकः इत्यादौ भावना गुणभूता तत्रापि क्लिप्तकार्यकारणभावानुरोधात् तस्यामेव अन्वयः इत्यवसीयते इत्यादि भूषणे प्रपञ्चितम्. So all this discussion is only showing a glimpse here. So these things are more detailed in the Vaiyakarana Bhushana. So what he is saying is pakta pachakaha ityadi asti. Pakta ityukte pakakarta. Pach dhatuhu asti. विक्लित्यनुकूलः व्यापारः तदाश्रयः इत्यर्थः. पाचकः इत्यत्रापि स एव अर्थः. अत्र कर्तुः एव प्राधान्यं भावना गुणभूता. सो कर्ता प्रधानः भावना अप्रधाना. तथापि कर्तुः कुत्र अन्वयः इति चेत् भावनायामेव अन्वयः. सो भावना may appear pradhana in some cases, apradhana in some cases. तथापि कारकस्य भावनायाम एव अन्वयः भवति. So the karakas depend on bhavana for their existence. यत्रापि पक्ता पाचकः इत्यादौ भावना गुणभूता तत्रापि क्लिप्त कार्यकारणभाव अनुरोधात् तस्यामेव अन्वयः. तस्यां नाम भावनायामेव अन्वयः इति अवसीयते इत्यादि भूषणे प्रपञ्चितम्. So he does not go. So there is something more to Dhaatvartha than what we have discussed. So tattu bhushane iti prapanchitam ityanena purvameva bhushanam virachitam iti spashtam nyayate. So it is very clear that he composed the Vaiyakarana Bhushana first and then came to the Bhushana Sara. So the Bhushana Sara collects or condenses the major arguments of the Vaiyakarana Bhushana. Okay. केचित्तु भूतले घटः देवदत्तः घटम् इत्यादौ अन्वयबोध आकांक्षा निवृत्त्योः अदर्शनात् न तद्व्यतिरेकेण साधुत्वलाभः इत्याहुः. केचन किं वदन्ति भूतले घटः
इत्यस्ति किं भूतले घटः अस्ति वा नास्ति वा इति आकांक्षा अस्ति आकांक्षा निवृत्तिः न भवति देवदत्तः घटम् इत्युक्ते किं घटं पश्यति वा घटं करोति वा घटं नाशयति वा इत्येवम् अन्वयबोध आकांक्षा निवृत्त्योः अदर्शनात् सो अन्वयबोधः न भवति देवदत्तः घटं किं कुत्र अन्वयः इति न ज्ञायते आकांक्षा निवृत्तिः अपि न भवति किं करोति इत्येवं रूपा आकांक्षा तिष्ठति अतः अन्वयबोध आकांक्षा निवृत्त्योः अदर्शनात् न तद्व्यतिरेकेण साधुत्वलाभः अतः क्रियां विना साधुत्वमेव न भवति इति केचन वदन्ति अर्थात् भूतले घटः इत्यस्य देवदत्तः घटम् इत्यस्य च साधुत्वमेव नास्ति किमर्थम् अन्वयबोधो न भवति आकांक्षा निवृत्तिश्च न भवति इति वदन्ति क्रियावाचकस्य अभावे आकांक्षा निवृत्तिः न भवति अतः क्रियावाचकपदाभावे साधुत्वमेव न इति केषाञ्चित् मतम् गामित्युक्ते कर्मनिर्दिष्टं कर्ता क्रिया च अनिर्दिष्टे इति भाष्यमस्ति अतः केचित्तु इत्यनेन अरुचिः प्रदर्श्यते so he says some people say that but actually according to Kaundabhatta it is not so साधुत्व विषये प्रश्नः नास्ति भूतले इति शब्दः साधुः घटः इति शब्दः अपि साधुः शब्द साधुत्व विषये अत्र विप्रतिपत्तिः न इति कौण्डभट्टस्य मतम् अतः एव केचित्तु आहुः इति वदति केचित् वदन्ति किम् अतः साधुत्वमेव न भवति क्रियावाचकपदमन्तरेण इति वयं तथा न ब्रूमः किन्तु क्रियावाचके एव अन्वयः भवति इति ब्रूमः इति कौण्डभट्टस्य मतम् अत्र भाष्यमपि अस्ति गाम् इति उक्ते गाम् इति कश्चित् वदति तत्र सः शब्दः एव असाधुः इति भाष्यकारेण नोच्यते कर्मनिर्दिष्टं कर्मणः प्रतीतिः गाम् गोशब्दः कर्म गोपदार्थः कर्म इति ज्ञायते गाम् इत्युक्ते कर्ता क्रिया च अनिर्दिष्टे क्रिया न निर्दिष्टा कर्ता अपि न निर्दिष्टः इति भाष्यम् अतः गाम् इत्युक्ते कर्म ज्ञायते इति उक्तत्वात् क्रिया अस्ति इति प्रतीयते किन्तु क्रिया न निर्दिश्यते तेन साधुत्वस्य हानिः न इति अर्थः एवञ्च सर्वत्र भावनायाम् अन्वयः भवतु इत्येव सिद्धान्तः न तु भावनां विना साधुत्वं न इत्यर्थः न केचित्तु तथा वदन्ति किन्तु अस्मन्मते साधुत्वं भिन्नं पुण्यजनकतावच्छेदकत्वं साधुत्वं किन्तु अत्र साधुत्वं क्रिययैव इत्यस्य कः अभिप्रायः इति चेत् अन्वयः क्रियया एव भवति क्रियया इत्यत्र भावनया एव अन्वयः इति भवति न तु so the sadhutva here does not mean those words are correct only because of the kriya this अन्वयः भावनायां भवति इत्येव सिद्धान्तः उद्दिष्टः कौण्डभट्टेन स्वयं उपपत्तिम् आह So he is also giving some more examples of why भावनान्वयः एव अंगीकर्तव्यः यदि पक्षेपि वत्यर्थः कारकञ्चनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्याः स्पृहि कल्पना एतत्तु नैयायिकैः उच्यते अर्थ अन्वयस्तु एवं यदि वत्यर्थः पक्षे अपि अन्वेति कारकं च नैयादिषु अन्वेति तर्हि चतुर्थ्याः स्पृहि कल्पना त्यज्यताम् सो इति कारिकायाः अन्वयः केचन नैयायिकाः अत्र नैयायिकमतस्य निराकरणार्थं प्रवृत्ताः दीक्षिताः क्रियां विना अन्यत्रापि वत्यादीनाम् अन्वयम् अङ्गीकुर्वन्ति नैयायिकाः पूर्वं किमुक्तं तेन कारकं प्रथमोवतिः इत्यादीनां क्रियया एव अन्वयः भवति इत्युक्तं नैयायिकैस्तु क्रियां विना अन्यत्र अन्वयः प्रदर्श्यते वत्यादीनां तत्तु न युज्यते इति तन्मतस्य खण्डनं कर्तुम् इयं कारिका प्रवृत्ता किमस्ति पक्षे वत्यर्थः वत्यर्थस्य पक्षे अन्वयः पक्ष इस् द टर्म हियर ऑफ द नैयायिकास् सो संदिग्धसाध्यवान् पक्षः इति सो दीस् आर सम टेक्निकल टर्म्स ऑफ न्याय
So they have sapaksha, they have vipaksha and paksha. Say for example, in Parvataha Vanhiman Dhumat Mahanasavat iti Anumanam. So it is the standard example of an Anumana according to Nayayikas. Kimuchyate Parvataha Vanhiman. So that mountain has fire. So how do we know that? Dhumat. So how we are inferring it? We are not able to see the fire. Tathapi Dhumat Vanhi Satta Anumiyate. So because of the smoke, we are inferring the presence of fire. Mahanasavat. Just like in the Mahanasa. Mahanasa is the kitchen, a cooking place. So we are saying that mountain has fire, which is inferred due to the presence of smoke, as in the case of the kitchen. That is, in the kitchen we are able to see both. Agnihi api drishyate, dhumaha api drishyate. Ataha yatra yatra dhumaha tatra vanhihi iti vyaptihi. So that is called vyapti. So wherever there is smoke, there is the existence of fire. So now when we see smoke without being able to directly see the fire, we infer the presence of fire. Okay. Here Parvata is called Paksha. So that in which the Sadhya, which is Vanhi, is Sandigdha, is not known. I mean, you are not sure whether the Parvata has Vanhi or not. Okay. So that is what you have to infer. Ataha, that is called Paksha. Sapaksha is that which always has the Sadhya. Yatha Mahanasa. So the kitchen always has fire. So it is called Sapaksha. And something like the Mahahradaha. So a pond which never possesses fire is called Vipaksha. Okay. Nishchita Sadhyavan Sapakshaha, Nishchita Sadhyabhavavan Vipakshaha. So that in which the absence of the Sadhya is definite, is a certainty, is called Vipaksha. That in which the presence of Sadhya is a certainty is called Sapaksha. That in which the presence of Sadhya is doubtful is Paksha. So atra Pakshaha nama Parvataha ityarthaha. Parvataha Vanhiman Dhumat Mahanasavat. Okay, so our problem here is about the Vat. Okay, Katham Mahanasavat kaha arthaha. Like the kitchen ityasti. Kintu Katham tatra Vatihi iti prashnaha. So किमर्थम् इत्युक्ते तेन तुल्यं क्रिया चेद्वतिः इति सूत्रेण वति प्रत्ययः वक्तव्यः अतः वैयाकरणमतानुगुणम् अत्र क्रिया भवेत् किन्तु नैयायिकाः क्रिया नापेक्षिता इति वदन्ति तन्मते किं भवति वत्यर्थः नाम सादृश्यं तुल्यं तुल्यत्वं नाम सादृश्यम् अर्थः तस्य सादृश्यस्य पर्वते अन्वयः कथं महानस प्रतियोगिक सादृश्यवान् पर्वतः. So sadrishya will have pratiyogi and anuyogi. So that to which you are comparing and that which is being compared. So atra mahanase mahanasa pratiyogikam yat sadrishyam tadvan parvataha. So tadanuyogi parvataha iti pakshe nama parvate vatyarthasya sadrishyasya anvayaha nayyayikai ruchyate. So they do not even go into kriya at all. So they directly say mahanasavat parvataha. Vatyarthasya parvate अन्वयः vatyarthah कः सादृश्यमेव vatyarthah तस्य पर्वते अन्वयः. So सादृश्यवान् पर्वतः किं तत्र प्रतियोगी सादृश्ये इति चेत् महानसः महानस प्रतियोगिक सादृश्यवान् पर्वतः इति पक्षे नाम पर्वते vatyarthasya सादृश्यस्य अन्वयः सर्वत्रापि पक्षे. So whichever anumana you take, the akara of the anumana is the same. You have the paksha, you have the sadhya, you have the hetu, and you have the drishtanta. Okay. So the vat always appears in the drishtanta. So it goes to the paksha. Vatyarthasya pakshe anvayaha iti nayyayikamatam kriya napekshiyate iti te vadanti. Asmavihi tatha vaktum na shakyate. Tena tulyam kriya chedvatihi ityasti. So Panina spashtam uktam. So the tulya has to be kriya. So unless there is a kriya, we cannot have vati. Ataha vayyakarnaihi anyaha margaha anusriyate. Mahanasaha ityanena kim uddishyate tatra mahanasa vritti vanhikartrika satta. So the existence of fire in the kitchen is intended. Parvataha ityanena parvata vrittihi vanhihi. So fire in the mountain. So asti iti adhyahriyate.
So we take the adhyahara of the satta kriya. Mahanasa vritti vannikartrika satta sadrishi. So the word Mahanasa itself indicates the presence of fire in the Mahanasa. So Mahanasa vritti vannikartrika satta tat sadrishi. So now what indicates a tulya sadrishya with that satta. Kriyayoho sadrishyam. So we say it is the sadrishya of kriya. So atra ka kriya iti chet satta kriya vannikartrika satta. So the existence of fire in the Mahanasa is similar to Parvata Vritti Vannikartrika Satta, to the existence of fire in Parvata. So Yadrishi Vannikartrika Satta Mahanase, Tadrishi Vannikartrika Satta Parvate Ityevam Vannikartrika Sattayaha Taulyam. So they say, we say, sorry, the Vaiyakaranas, we say that the sadrishya there is because of the kriya. So atrapi kriyaya eva. We are not saying the prayoga is wrong. Prayogastu shuddhaha. Kintu katham tasya sadhutvam iti chet evam kriya moolakameva bhavati. So we take the meaning of vati in association with kriya, because the sutra is very clear in this case. Tena tulyam kriya ched vatihi. Nayayikastu pakshe vatyarthasya anvayah iti vadanti. यदि पक्षेपि वत्यर्थः कारकञ्च नन्यादिषु एवं भूतले न घटः इत्यस्ति अस्य कथम् अर्थः गतवर्गेपि अस्माभिः दृष्टं भूतले घटः न अस्ति अस्ति इत्यध्याह्रियते घटकर्तृकसत्तायाः अभावः सो अत्र क्रियया एव नन्यः अन्वयः भवति इति वैयाकरणाः नैयायिकाः किं वदन्ति भूतलनिष्ठ अधिकरणता निरूपित आधेयता भाववान् घटः भूतलम् अधिकरणं तन्निरूपित आधेयता घटे अस्ति चेत् भूतले घटः सः आधेयतायाः अभावः अस्ति चेत् सा भूतले न घटः so they do not go into kriya again so adhikaranata is the support adheya is that which is present in the adhikarana so adheyata nasti iti sakshat bhutalasya nanyah ghatasya parasparam अन्वयं प्रतिपादयन्ति भूतलनिष्ठ अधिकरणता निरूपित आधेयता भाववान् घटः कर्तुः घटस्य साक्षात् नयर्थे अभावे अन्वयः क्रियां विना नैयायिकैः अंगीक्रियते वैयाकरणैस्तु भूतलनिष्ठ अधिकरणता निरूपित आधेयतावद् घटकर्तृक सत्ता भावः so we do not directly accept the anvaya of bhutala and ghata through 9 okay so the bhutala is adhikarana tannirupita adheyata ghate asti tadrisha ghatasya satta bhavah pratipadyate bhutale na ghatah so we are not saying that bhutale na ghatah means that there is no adheyata related to the bhutala in that ghata. We are saying there is the absence of the existence of a ghata which has adheyata with adhikarana as with bhutala as adhikarana. Bhutala nishtha adhikaranata nirupita adheyatavan yaha ghatah tatkartrikasya sattayaha abhavah. So adheyatayaha eva abhavah ghate प्रतिपाद्यते नैयायिकैः अस्माभिस्तु घटे आधेयता भवति तादृशस्य घटस्य सत्तायाः अभावः सो क्रियामूलकः एव अन्वयः वैयाकरणैः अङ्गीक्रियते तैस्तु नाङ्गीक्रियते तर्हि कथं कारकत्वं भूतलस्य कारकत्वं कथं हाउ डू यू कॉल इट एन अधिकरण विथआउट अ क्रिया इज आवर प्रॉब्लम बिकॉज़ कारके इत्यधिक्रियते क्रियान्वये एव कारकत्वं भूतलस्य अधिकरणत्वं कथं घटस्य कर्तृत्वं कथं सो परस्पर अन्वयः वक्तुं शक्यः किन्तु कारकत्वं कथं सम्भवति इति वैयाकरणानाम् आक्षेपः एवं भूतले घटः इत्यत्रापि अस्ति इत्यध्याहारः क्रियते नैयायिकमते तु भूतलनिष्ठ अधिकरणता निरूपित आधेयतावान् घटः कारकाणां परस्पर सम्बन्धः उच्यते तत्र क्रियायाः अपेक्षा नास्ति इति नैयायिकाः भूतलघटयोः
क्रियां विना परस्परान्वयः उच्यते किन्तु वैयाकरणैः नाङ्गीक्रियते भूतलनिष्ठ अधिकरणता निरूपित आधेयतावत् घटकर्तृकसत्ता so it means there exists a ghata which is related to which has bhutala as the adhikarana iti existence sattayaah eva प्राधान्यम् अस्माभिः अङ्गीक्रियते अतः अस्ति इति अध्याहारः क्रियते किन्तु नैयायिकाः किं कुर्वन्ति यदि पक्षेपि वत्यर्थः पक्षे अन्वेति कारकञ्च नन्यादिषु कारकाणि नयर्थे अन्वयं प्राप्नुवन्ति अथवा परस्परं वा अन्वीयन्ति क्रियायाः अपेक्षा नास्ति इति वदन्ति अत्र पर्वतो वह्निमान् धूमात् महानसवत् भूतले न घटः भूतले घटः इत्यादि पदात् so now Kaundabhatta is getting into explaining this karika एवमादिषु अनुशासन विरोधे अपि यदि साधुत्वम् अन्वयबोधश्च अभ्युपेयते सो अनुशासन विरोधे अनुशासनं नाम शास्त्रं पाणिनीय सूत्र विरोधः स्पष्टमस्ति इत्युक्ते यदि क्रियायाः अध्याहारः नाङ्गीक्रियते तर्हि अनुशासन विरोधः अस्ति यतोहि तेन तुल्यं क्रिया चेद्वतिः इत्युच्यते कारके इत्यधिक्रियते तद्विना अपि अनुशासन विरोधे अपि यदि साधुत्वम् अन्वयबोधश्च अभ्युपेयते ते प्रयोगाः साधवः तत्र अस्माकं विप्रतिपत्तिः नास्ति अन्वयबोधश्च किन्तु अन्वयबोधः अपि क्रियां विना एव यदि अभ्युपेयते अङ्गीक्रियते तर्हि त्यज्यतां चतुर्थ्या स्पृहिकल्पना चतुर्थ्याः स्पृहिकल्पना अपि त्यज्यताम् इत्यर्थः कोऽर्थः तेन तुल्यं क्रिया चेद्वतिः इति स्पष्टम् अनुशासनं तद्विरुद्धतया अक्रियया वतेः योगः अङ्गीक्रियते अर्थात् तत्र क्रियासादृश्यं न प्रतिपाद्यते नैयायिकैः तर्हि अन्यत्रापि पाणिनिसूत्रविरोधः भवतु सो कदाचित् एवं कुर्वन्ति अर्थात् पाणिनीयसूत्रविरोधे सत्यपि यथेच्छम् अथवा स्वेच्छया अन्वयम् अङ्गीकुर्वन्ति किन्तु कदाचित् किं कुर्वन्ति पुष्पेभ्यः इति कदाचित् उच्यते चतुर्थी विभक्तेः प्रयोगः तत्र नैयायिकैः किम् उच्यते चतुर्थ्याः साधुत्वं वक्तव्यं कथं चतुर्थी इति चेत् स्पृहयति इत्यस्य अध्याहारम् उपगच्छन्ति अर्थात् पुष्पेभ्यः इति यदि चतुर्थी अस्ति तर्हि स्पृहयतेः अध्याहारः कर्तव्यः किमर्थम् स्पृहेरीप्सितः इति सूत्रेण स्पृहयतेः योगे चतुर्थी विभक्तिः उच्यते अतः चतुर्थी विभक्तिं साधयितुं स्पृहेरीप्सितः इति सूत्रं ते प्रामाण्यं मन्यन्ते so in some cases they take sutra as pramana whereas in some other cases they do not take sutra as pramana किमर्थम् एवम् अनुशासन अनुरोध तौल्ये अनुशासनेन अनुरोधः नाम अङ्गीकारः यदि अस्ति तर्हि समानं भवेत् यदि चतुर्थी किं स्पृहेरीप्सितः इति अनुशासनानुरोधेन पुष्पेभ्यः इत्यत्र चतुर्थ्याः साधुत्वं मन्यते तर्हि पर्वतो महानसवत् भूतले न घटः इत्यादिष्वपि पाणिनिसूत्रानुरोधेन क्रियया अन्वयः अङ्गीकर्तव्यः यदि तत्र नाङ्गीक्रियते तर्हि अत्रापि मास्तु कथञ्चित् साधयन्तु सूत्रविरोधे सत्यपि अनुशासन अनुरोध तौल्ये अर्धजरतीयम् अयुक्तम् अर्धजरतीयन्यायः इति कश्चित् न्यायः so it means taking into consideration partly so क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः you take half and half okay you don't accept anything completely यथा अत्र पाणिनिः प्रमाणत्वेन अङ्गीक्रियते चेत् सर्वत्र अङ्गीकर्तव्यं यदि सः प्रमाणं न इति वदन्ति तर्हि कुत्रापि मास्तु क्वचित् तु पाणिनिसूत्रं प्रमाणत्वेन तैरपि प्रतिपाद्यते क्वचित् तु तस्य प्रामाण्यं नाङ्गीक्रियते इत्येतत् अयुक्तम् अतः सूत्रप्रामाण्यम् अनुरुध्य एतेषु सर्वेषु ये अष्टौ पदार्थाः निर्दिष्टाः तेषु सर्वेषु क्रियान्वयः अङ्गीकर्तव्य एव इति कौण्डभट्टः Yes. Hello. वदतु भानुप्रकाश
Sowmya, can you hear me, ma'am? Yes, I can hear you. Here, one question is, the Nayayikas do not need Ekating Vakyam. Yes. So, in that, even though there is no Kriya, they have no problem. That is the reason why. So it is not for the Vakya. We are also not saying that Ekating Vakyam. We are not saying that they need Kriya for the Vakya. We are saying they will have to accept Kriya for the Anvaya of these factors, because without Kriya you cannot have Vat, the Vati Pratyaya. It is, we are not talking about the Vakya, whether it is a Vakya or not is fine. So the Vatu Pratyaya you cannot have, because the Sutra says Tena Tulyam Kriya Ched Vatihi. If the Kriya is Tulya, then you have Vati. So how can they say that Vati can be related without Kriya? Similarly, when the Adhikara says Karake and the Karakadhikara means Kriya Yoge Eva Karaka Samnya Bhavati, how can you have Adhikarana and Karta without a Kriya? That is the question, not about the Vakya itself. One more thing, ma'am. Professor Alvar, who is teaching the Nayayika, Tarka Sangraha, yeah. He once mentioned that it seems the Nayayikas do not completely accept Panini. That is what he is also saying. Ardhajaratiyam. They don't accept completely. Why? For example, he says there is a Ghatappa Jati. According to Panini, they cannot be one more Tva for that. He says Ghatat Tattva is also accepted in Nayayika system. And they do. I mean, if you look at this one, there is a lot of cases. I mean, if you are looking at just the Shabdas, there are several cases. I mean, say the Dhumat itself is problematic according to Vyakaranas, because Panini says Hetau Tritiya, Hetuvachaka Tritiya Bhavati, Vibhasha Gune Astriyam. If it is not Strilinga and if it is a Guna, then you can have an optional Panchami for Hetu. But Dhuma is not a Guna. So the Panchami Vibhakti in Dhuma itself is problematic for us. And there are many such cases. They also have that, you know, there is Kalina. There is, I mean, in those Vakyas you always have that Kalina. Which is again, I mean, there are such problems are there. But the thing, I mean, see, for the sake of Vada, what he's saying here is, I mean, not going into saying that their Padaprayoga is wrong. Here we are taking their Anvaya, where they are totally ignoring the Paninian Sutra, whereas in some cases, Yatha Pushpebhyaha Ityadishu, Panini Sutra meva Pramanyena Angikurvanti. It is a fact what he says, that I mean they will not accept Panini completely. So wherever he is Anukula to their Siddhanta, they take it, and wherever it is not Anukula, they leave it. And we say it is not right because it is Ardhajaratiya. So either take him as Pramana or don't take him as Pramana. So in some cases they use Panini to defend their own whatever Siddhanta. In some cases they don't care for what Panini says, and we say okay, it is Anyaya. I mean, see, any other questions? Okay, so we'll stop here. We've already overshot our time quite a bit, so I think please read the Karikas by yourself. We will see in the next class. Hopefully, we should be able to complete the Dhaatvartha Prakarana by the next class. We have 3 more Karikas, so maybe the next class we will try to complete the Dhaatvartha Prakarana. श्रीलक्ष्मी रमणं नौमि गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते